प्रातस्मरामि गणनाथमनाथ बन्धुम् सिन्धूरपूर्णपरिशोभितकण्ठयुग्मम् उत्तण्डविघ्नपरिखण्डन चण्डदण्डम् आगण्डलादिसुरनायक वृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलम् च वरम् दधानम् तम् दुन्दिलम् दिरदनाशिभयम् च सूत्रम् पुत्रम् विलासचतुरम् शिवयोः शिवाय प्रातर्भजालम्बभयदम् निजभक्तशोक दावानलम् सुरवरम् वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाहम् उत्साहवर्धनमहम् सुतमीश्वरस्य श्लोकत्रयमिदम् पुण्यम् यः पठेत् प्रयतः पुमान् प्रातरुत्थाय सततम् ससाम्राज्यमवाप्नुयात्। प्रातस्मरामि भवभीतिहरम् सुरेशम् गङ्गाधरम् वृषभवाहनमम्बिकेशम् खड्वाङ्गशूलवरदाभयहस्तमीशम् संसाररोगहरमौषधमद्वितीयम् प्रातर्नमामि गिरिशम् गिरिजार्धदेहम् सागस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरम् विजितविश्वमनोभिरामम् संसाररोगहरमौषधमद्वितीयम् प्रातर्भजामि शिवमेकमनन्तमाद्यम् वेदान्तवेद्यमनघम् पुरुषम् महान्तम् नामानि वेदरहितम् षडभावशून्यम् संसाररोगहरमौषधमद्वितीयम् प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीम् परेशाम् प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुरप्रमुखदैत्यविनाशदक्षाम् ब्रह्मेन्द्ररुद्रमुनिमोहनशीललीलाम् चण्डीम् समस्तसुरमूर्तिमनेकरूपाम् प्रातर्भजामि भजतामभिलाषदात्रीम् धात्रीम् समस्तजगताम् दुरितापहन्त्रीम् संसारबन्धनविमोचनहेतुभूताम् मायाम् पराम् समधिगम्य परस्य विष्णो मर्तरोगशिरोपरिस्थितनृत्यमानपदाम्बुजम् भक्तचिन्तितसिद्धिदानविचक्षणम् कमलेक्षणम् भुक्तिमुक्तिफलप्रदम् भुवि पद्मजाच्युतपूजितम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् विद्धतप्रियमर्चितम् कृतकृच्छ्रतीव्रतपोव्रतैः मुक्तिकामिभिराश्रितैर्मुहुर्मुनिभिः मुक्तिदम् निजपादपङ्कजसक्तमानसयोगिनाम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् कृत्तदक्षमखाधिपम् वरवीरभद्रगणेन वै यक्षराक्षसमर्त्यकिन्नरदेवपन्नगवन्दितम् रत्नभुक्गणनाथ भ्रमराचिताङ्घ्रिसरोरुहम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् नक्तनाथ कलाधरम् नगजापयोधरमण्डल लिप्तचन्दनपङ्ककुङ्कुममुद्रितामलविग्रहम् शक्तिमन्दमशेषसृष्टिविधानके सकलम् प्रभुम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् रक्तनीरजतुल्यपादपयोजसन्मणिनूपुरम् बन्धनत्रयभेदपेशलपङ्कजाक्षशिलीमुखम्
हेमशैलशरासनम् पृथुचिञ्चिनीकृतदक्षकम् दक्षिणामुखमाश्रये मम सर्वसिद्धितमीश्वरम् यः पठेच्छ दिने दिने स्थलपञ्चरत्नमुमापते प्रातवे मया कृतम् निखिलाचतूलमनोनलम् तस्य पुत्रकलत्रमित्रदनादि सन्तु कृपाबलात् ते महेश्वर शङ्करा किल विश्वनायक शाश्वत।